entire verses of Shri Lakshmi Ashtotra Shatanama Stotram. Shri Devyovacha Deva Deva Mahadeva Trikalagnya Maheshwara Karunakara Devesha Bhaktanugraha Karaka Ashtottara Shatam Lakshmya Shrotum Ichchami Tattvataha. Ishvara Uvacha देवी साधु महाभागे महाभाग्य प्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपाप प्रणाशनं सर्वदारिद्र शमनं श्रवणात् मुक्तिमुक्तिदं राजवश्यकरं दिव्यं गुह्यात् गुह्यतमं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्तानां निधीनां नित्यदायकं समस्तदेव संसेव्यम् अणिमाद्यष्टसिद्धिदं किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकं तव प्रीत्याद्य वक्ष्यामि समाहितमनः शृणु अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी अंगन्यासकरन्यास सहित्यादि प्रकीर्तितः ध्यानम् वंदे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदाम् हस्ताभ्याम भयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टबलप्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पंकज शंख पद्मनिधिभिर्युक्तां सदा शक्तिभिः सरसी जनयने सरोजहस्ते धवलतरां शुभगन्धमाल्य शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन भूतिकरी प्रसीद मह्यम्। ओम प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वदां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामां क्षीरोदसंभवाम् अनुग्रहप्रदां बुद्धिं अनगां हरिवल्लभां अशोकां अमृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां इन्दुशीतलां आलादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धराम् उदारांगां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदां नृपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्र गंगाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसीजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षि श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमल कोमल गर्भ गौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये त्रिकालं यो जपेद् विद्वान् षण्मासं संवितेन्द्रियः
दारिद्र्यमोचनं कृत्वा सर्वम् आप्नोति यत्नतः। देवी नाम सहस्रेषु पुण्यम् अष्टोत्तरं शतं। येन श्रियम् अवाप्नोति कोटिजन्म दरिद्रतः। भृगुवारे शतं धीमान् पठेत् वत्सरमात्रकम्। अष्टैश्वर्यम् अवाप्नोति कुबेरैव भूतले। दारिद्र्यमोचनं नाम स्तोत्रम् अम्बा परं शतं। येन श्रियम् अवाप्नोति कोटिजन्म दरिद्रतः। भुक्त्वा तु विपुलान् भोगान् अस्याः सायुज्यमाप्नुयात्। प्रातः काले पठेत् नित्यं सर्वदुःखोपशान्तये। पठं सुचिन्तये देवीं सर्वाभरणभूषितां। श्री लक्ष्मी अष्टोत्तर शतनाम स्तोत्रम संपूर्णम। हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे रामा राम राम हरे हरे।